व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्र साम्प्रतं पंक्ति 20, 30, 40, 50, 60, 70, 90, 100 इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने परिणामिनि चेत् पुनः स्वार्थे प्रत्यय विधानम् इति वार्तिकस्य व्याख्यानं कृतमासीत्, यत्र एते 20 शब्दाः चेत् परिणामिनि अर्थे स्युः तर्हि यत् प्रत्ययविधानं भवति तस्वार्थे एव स्यात् इत्येव वार्तिकारः कथयति। पूर्वं वार्तिक अवतरण विषये एवं तर्हि परिणामिनि 20 भविष्यन्ति इत्युक्तमस्ति। वार्तिकं परिणामं चेत् पुनः स्वार्थे प्रत्ययविधानं करणीयं। यथा अत्र 20 परिमाणम् अस्य इति 20 संघः, एवं रूपेण अत्र स्वरूपं भवति एतस्य। एतद्विषये तत्र प्रदीपकारेणापि व्याख्यानम् आसीत्। 2 दशितौ परिमाणं यस्य सः संघः 20 इत्यभिधीयते। दशतः इति दशानां समुदायः, 2 दशतौ 2 दशक समुदाय इति तात्पर्यं भवति। तो 2 दशतौ परिमाणं यस्य सः संघः 20 इति कथ्यते। तत्र 20 परिमाणं यस्य संघस्य इति विचारे संघान्तरस्य परिणामिनः असंभवात् अत्र 20 संघः इति सिद्धये अत्र 20-30भ्यां ढ्वुन संज्ञायाम् इति सूत्रेण ढ्वुन प्रत्ययः अत्र स्वार्थे वक्तव्यः, न तु अर्थविशेषे इति अत्र कथितं वर्तते। एतद्विषये पुनः शङ्कते कयितेन ननु यदा द्रव्याणि परिमाणीनि अर्थात् परिणामिनः द्रव्याणि सन्ति, परिमाणीनि द्रव्याणि सन्ति, तर्हि 20 शब्दाभिधेयानि तदा संघे परिणामिनि अत्र प्रत्ययः सिद्ध्यत्येव। यथा 20 गावः परिमाणम् अस्य इति 20 संघः इति एव, तर्हि 20 शब्देन संघस्य विधानं प्राप्नोति। अर्थात् 20 शब्देनैव तस्य संघस्य परिमाणः अत्र सिद्ध्यति।
तदा अत्र स्वार्थे प्रत्ययः कथनीयः। एवं तर्हि विंशतिशब्देन संघस्य विधानं प्राप्नोति। न च इष्यते विंशतिः गोसंघः इति नेष्यते। अर्थात् विंशकः संघः इति इष्यते। तस्माद् यदा संघे परिणामेन विंशत्यादयः निपात्यन्ते तत्र तेषां केवलानां प्रयोगः मा भूत् इति पुनः स्वार्थे नित्यं प्रत्ययः कथनीयः इति एतस्य तात्पर्यम्। अर्थात् डुनस् प्रत्ययः यः भवति सः अत्र स्वार्थे भवति। संघस्य कथनं तु तत्र विंशति इति शब्देन विकृति इत्यर्थः। एतदेव समाधानम् अत्र नागेशभट्टोऽपि वदति यत् तदन्तादित्यर्थः सः एव अर्थः बोध्यः अन्यथा अधिकारात् आहीयेष्वेव अर्थेषु सः प्रत्ययः स्यात्। अत्र स्वार्थे न भवेत् इति एवं तात्पर्यमाह नागेशभट्टः कैयटस्य। अत्र अग्रे वार्तिकं वर्तते षष्ठी वचनविधिश्च। षष्ठ वचनविधिश्च इति वार्तिकस्य किं तात्पर्यम्? अत्र उच्यते षष्ठी च विधेया। अर्थात् यत्र संख्यावाची शब्दः वर्तते तत्र गवां विंशतिः एव रूपेण षष्ठी विधेया। ये तो एवं प्रयोगः भवति यदा परिणामी वाची अत्र विंशति परिणामवाचिनः अत्र चेत् विंशत्यादयः शब्दाः स्युः तर्हि गवां विंशति इति प्रयोगः न स्यात्। विंशतिः गावः इत्येव प्रयोगः स्यात्। यतो हि द्रव्यम् अभिहितं तस्य अभिहितत्वात् तत्र षष्ठी न प्राप्नोति। अतः विंशतिः गावः इत्येव स्यात्। गवां विंशतिः इति प्रयोगः न स्यात्। अपि च अत्र एकवचनमेव विधेयं स्यात्। विंशतिः गावः इत्येव स्यात्। गोभिः सामानाधिकरण्यात् बहुषु बहुवचन इति बहुवचनं प्राप्नोति। यदा अत्र परिणामीवाची भवति परिमाणीवाची भवति अत्र परिमाणीवाचिनः विंशत्यादि परिमाणवाचिनां विंशत्यादीनां सत्त्वात् अत्र सामानाधिकरण्यात् बहुतवीक्षां विंशतिः गावः इति नहीं अथवा विंशतयः गावः इत्येवं रूपेण तत्र बहुवचनं स्यात्। एकवचनं च अत्र विधेयं भवति। तो एवम् एते दोषाः अत्र कथिताः वर्तन्ते। एतद्विषयेपि कैयटस्य शोभनं व्याख्यानं वर्तते। कैयटः कथयति संघे परिमाणिनि विंशत्यादीनां केवलानां नित्यं प्रयोगः नेष्यते। भिन्नेषु तु द्रव्येषु परिमाणिषु प्रत्योत्पत्तौ आश्रियमाणानां विंशतिशब्दे तत्र प्रत्योत्पत्तौ आश्रियमाणायां विंशतिशब्देन द्रव्याणाम् अभिधानात् व्यतिरेकाभावात् गवां विंशतिः इति षष्ठी न प्राप्नोति। संख्यावाची यदा भवति विंशतिशब्दः तदैव गवां विंशतिः इति प्रयोगः स्यात्। अपि च द्रव्यसामानाधिकरण्यात् तत् बहुवचनस्य प्रसंज्ञा स्यात्। विंशतयः गावः इति प्रयोगः स्यात्। विंशतिः गावः इति प्रयोगः न स्यात्। एवं रूपः अत्र कश्चन दोषः अत्र उत्पात्तः परिमाणिनः अत्र परिमाणिनि अर्थे यदा विंशत्यादयः स्युः तदा। एतद्विषये अत्र अग्रे तत्र वार्तिकं वर्तते। अनारंभो वा प्रातिपदिक विज्ञानात् यथा सहस्रादिषु अथवा अनारंभो वा पुनर्विंशत्यादीनां न्याय्यः। अनारंभो वा अर्थात व्युत्पत्ति पक्षे
दूषणान्यभिधाय अव्युत्पत्ति पक्षम निर्दोषम आश्रित्य आरंभम प्रत्याख्यातुम करोति अनारंभो वा। अत्र वा इति शब्दः तर्हि अर्थे वर्तते, तर्हि अनारंभः इति, अर्थात एतस्य आरंभः न कथनीयः। कथं? यथा सहस्रादि शब्दः, सहस्रम, लक्षम, कोटिः इत्यादि शब्दाः यथा तेषां व्युत्पत्तये किमपि सूत्रं नास्ति, तथैव एतत् सूत्रस्यपि आरम्भः न करणीयः इत्यर्थः। यथा सहस्रादि शब्दः अव्युत्पन्नः तथैव 20 प्रभृतयः अपि शब्दाः अव्युत्पन्नाः इति तत्र ज्ञातव्यं वर्तते। तो सहस्रवद् अव्युत्पन्नाय 20 अत्र एतेषाम् अर्थवधातुरप्रत्ययः प्रातिपदिक सूत्रेण प्रातिपदिक संज्ञा स्यात्, अर्थवत् सूत्रेण अनुज्ञात साधिमानः एते संख्यायां वर्तते, संख्ये च वर्तते प्रयोग भेदात्। तो प्रयोग भेदेन यथा संख्यायां वर्तन्ते तथा गवां 20 इति प्रयोगः भवति। यदा संख्यार्थे तत्र संख्ये अर्थे वर्तन्ते तदा 20 गावः इति प्रयोगः भवति। तो प्रयोग भेदेन आक्षेपादि तत्र तो अत्र प्रयोग भेदेन अक्षादिवत अत्र अनेकार्थतया स्वभावतः वर्तमानाः एते 20 प्रभृतयः शब्दाः रूढिशब्दत्वात् नियतलिङ्गसंख्याः, यथा आपः शब्दः, दारः इति शब्दः बहुवचनान्ततया प्रयुज्यन्ते। तत्र आपः शब्दः स्त्रीलिङ्गे, दारः शब्दः पुल्लिङ्गे प्रयुज्यते। तथैव एते 20 शब्दाः एकवचनान्तत्वेन एते सिद्धाः भवन्ति। एवं रूपेण अपि तत्र ज्ञानं कर्तुं शक्यते। तद्धिया अत्र अनारम्भो वा प्रातिपदिक विज्ञानात् यथा सहस्रादिषु इति वार्तिकमुपात्तम्। एतस्य वार्तिकस्य व्याख्यानमपि तथैव भगवता भाष्यकारेण विहितम्। अनारम्भो वा पुनः 20 न्यायः, अर्थात् एतेषां तत्र अनारम्भः एव करणीयः। कथं सिद्ध्यति? प्रातिपदिक विज्ञानात्। कथं प्रातिपदिक विज्ञानं वर्तते? तत्र उच्यते 20 अव्युत्पन्नानि प्रातिपदिकानि यथा सहस्रादिषु, अर्थात् यथा सहस्रादि शब्दाः तत्र अव्युत्पन्नाः वर्तन्ते तथैव एतस्यापि अव्युत्पन्नत्वं एतेषाम् अव्युत्पन्नत्वं स्वीकरणीयं 20 इति कथनस्य भाष्यकारस्य आशयः। तद् यथा सहस्रम्, अयुतम्, अर्बुदम् इत्येते शब्दाः तत्र अव्युत्पन्नतया गृह्यन्ते तथैव 20, 30, 40, 50, 60, 70, 90, 80, 90 इत्यादि शत इति शब्दाः अपि तत्र तथैव अव्युत्पन्नत्वेन स्वीकरणीयाः इति समाधानम् अत्र अपेक्षितम्। अत्र पुनः समाधानं वदति भाष्यकारः यत् एतत् सूत्रस्य अनारम्भः न विधेयः। भवतः कथनम् अस्ति यः सहस्रादि शब्दवत् एतेषामपि अव्युत्पन्नता स्वीकरणीया, तन्न समीचीनम्। यथा सहस्रादिषु इत्युच्यते, अथ सहस्रादिषु कथं भवितव्यं? सहस्रं गवां, सहस्रं गावः, सहस्रगवं, गोसहस्रम् इति एवं रूपेण प्रयोगः भवति। तो यावता अत्रापि सन्देहः भवति। सहस्रं गावः इति भवतु, सहस्राणि गावः इति भवतु, गवां सहस्रम् इति भवतु, तत्र सहस्रं गावः इति भवतु, किं वा स्यात्? तत्र उच्यते नासूया कर्तव्या यत्रानुगमः क्रियते। अनुगमः नाम ज्ञानं। तो यत्र ज्ञानं क्रियते तत्र असूया न कर्तव्या, अर्थात यथा परंपरया तस्य शब्दस्य प्रयोगः उपलभ्यते
तथैव तस्य प्रयोगः करणीयः इत्यर्थः। इति विषयेपि एतस्य भाष्यस्य भाष्यस्य तात्पर्यम् अत्र कैयटः कथयति। अत्रायमर्थः अक्षादयः परस्परान्वितानेकार्थाभिधायिनः भिन्नासु जातिषु रूढशब्दा एव न तु यौगिकाः वर्तन्ते। एवं विंशत्यादयः सहस्रादयश्च शुक्लादिवत् गुणिनि यौगिकाः एव। यथा विंशत्यादयः सहस्रादयः शुक्लादिवत् यथा शुक्लादि शब्दाः यौगिकाः गुणिनि वर्तन्ते तथैव एतेपि गुणिनि यौगिकाः एव वर्तन्ते। नई संख्या निरपेक्षा संख्येय विशेष में ते प्रत्याययन्ति। अर्थात एतेषाः तत्र विंशत्यादयः शब्दाः संख्या निरपेक्षाः अर्थात संख्यार्थं दूरीकृत्य संख्ये विशेष्यम् एते न प्रत्याययन्ति। अर्थात संख्याम अपि प्रत्यायन्ति संख्येयम अपि प्रत्यायन्ति संख्या सापेक्षम तत्र संख्येयम प्रत्यायन्ति इति एतेषां स्वरूपं वर्तते। येन एषां रूढशब्दत्वम् उच्येत। अतः एते रूढशब्दाः न सन्ति अपितु व्युत्पन्नाः सन्ति। एते शब्दाः यौगिकाः सन्ति। यदुच्यते अत्र यावतापि अत्र सन्देहः को एषां मुख्यः अर्थः को वा सोऽयम् इति सम्बन्धात् औपचारिकः इति सन्देहः। तत्र नासूया कर्तव्यत्रानुगमः क्रियते इत्यस्य किं तात्पर्यं वाक्यस्य। उच्यते अननुगमः हि दोषाय। अननुगमः दोषाय भवति। यत् अर्थात् यस्य अननुगमः तस्य व्यवहारे प्रयोगः एव न भवितुमर्हति। अयमेव दोषः। अशक्यः वा अनन्त्या सर्वशब्दानुगमः। यथा पूर्वमेव भाष्यकारेणापि उक्तमासीत् अनन्ता वै शब्दाः तेषां प्रतिविधपाठेन ज्ञानं न कर्तुं शक्यते। अतः व्याकरणस्य आवश्यकता भवति। एवं शब्दानुगमः तत्र अनन्ताः शब्दाः सर्वेषां शब्दानां तत्र अनुगमः न कर्तुं शक्यते। न तु अतः येषाम् अनुगमः भवति तेषाम् अनुगमः करणीयः। येषां न भवति तेषां विषये न चिन्तनीयः। सर्वे शब्दाः अनुगमनीयाः इति तु न इति असूया न कर्तव्या तस्य तात्पर्यम्। न तु अनुगमः एव स्वप्रज्ञापराधात् अशक्यार्थविशेषनिश्चयत्वात् दोषत्वेन उद्भावनीयः इति एतस्य नासूया कर्तव्या यत्र अनुगमः क्रियते। अर्थात येषाम् अनुगमः प्राप्तः तेषाम् अनुगमः करणीयः। येषाम् अनुगमः नैव कर्तुं शक्यते तेषाम् अनुगमः नहि तेषां तथैव तेनैव रूपेण रूढिरूपेण तेषां तत्र स्वीकारः करणीयः इति एतस्य तात्पर्यं वर्तते। अत्र विषये नागेशः अपि किञ्चित् वदति। सः कथयति सोऽयं सम्बन्धात् इति रूढिशब्देन रूढिशब्दत्वम् उच्यते इति प्रतीकमादाय शुक्लादीनां यौगिकत्वं वदता वार्तिकृता इदं वक्तुम् अनुचितम्। यदा शुक्लशब्दः यथा वर्तते तो शुक्लशब्दस्यापि यदा तत्र व्युत्पत्तिः कर्तुं शक्यते तर्हि नव तत्र 20 प्रभृतीनां व्युत्पत्तिः कथं कर्तुं शक्यते इति एवं रूपेण वार्तिकृत विषये अयं दोषः उद्भावितः वर्तते इति तात्पर्यं वर्तते। अग्रे तावत् पुनः दोष विषये अत्र चिन्तनमस्ति। ननु चोक्तं विंशात्यादयो दशदर्थे इति चेत् दशर्थे चेत् समासवचनानुपपत्तिः। दशदर्थे दशतः 10 समूहार्थे विंशत्यादयः शब्दः यदा दशदर्थेषु द्वयोः दशतोः द्वौ दशतौ परिमाणम् अस्य त्रयः दशतः परिमाणम् अस्य एवमेव 4 दशतः प्रमाणम्
परिमाणम अस्य एवं रूपेण यदा स्वीक्रियते तर्हि अत्र समासः कथं स्यात्? विंशत्यादः दशरथे समासवचनानुपपत्तिः समासः न भवितुमर्हति समुदायबोधकत्व स्वीकारेण। परिणामिनि चेत् पुनः स्वार्थे प्रत्यय विधानम्। परिणामिनि अर्थे चेत् विंशत्यादयः शब्दाः वर्तन्ते तर्हि स्वार्थे प्रत्यय विधानं स्यात्। षष्ठी वचन विधिश्च न सिद्धेत्। अतः एतस्य प्रश्नस्य समाधानं कथं करणीयं भवेत् इति विषये इति आक्षेप विषये भाष्यकारः सर्वमपि समाधानं प्रस्तौति। कथयति नैष दोषः समुदाय विंशत्यादयः भविष्यन्ति। अर्थात् विंशतिः शब्दस्य अर्थः भवति द्वयोः दशतोः समुदायः एवं। अतः समुदाय इति भवति। एवं त्रिंशत् इत्यस्य शब्दस्य अर्थः भवति त्रयाणां दशतां समुदायः, चत्वारिंशत् चतुर्णां दशतां समुदायः, पञ्चाशत् पञ्चानां दशतां समुदायः परिमाणमस्ति इति रूपेण। तो एवं समुदाय विंशत्यादयः भविष्यन्ति। प्रश्नः भवति तर्हि समुदाये एतेषां प्रयोगः भवतु इति एव रूपेण पंक्ति 20 इति सूत्रे अत्र तादृशं पदं देयं येन एतादृशं व्याख्यानम् एतस्य सूत्रस्य स्यात् इति काचन जिज्ञासा आयाति। अतः भाष्यकारः कथयति समुदाय विंशत्यादयः भविष्यन्ति। तत्र प्रश्नः भवति किं वक्तव्यम् एतत्, अर्थात् विधिरूपेण एतस्य विषये कथनीयं वा? सूत्रे अयं समुदाय इति शब्दः तत्र योजनीयो वा स्यात्? उच्यते नहि, न वक्तव्यम्। तर्हि यदा उच्चरितः एव शब्दः प्रत्यायकः भवति, यदा तस्य उच्चारणमेव नास्ति तर्हि अर्थे कथं समावेशः स्यात् इति प्रश्नः उदेति। कथम् अनुच्यमानं गंस्यते? उच्यते संघः इति वर्तते। अत्र संघः इत्यस्य अनुवृत्तिर्भवति एतस्मिन् सूत्रे। यतोहि यत् एतत् सूत्रं वर्तते तद् विषये अत्र वदति भाष्यकारः। यतः अत्र संख्यायाः संज्ञा संघसूत्राध्ययनेषु इति सूत्रे संघ शब्दे स्वरितत्व प्रतिज्ञानं विधाय क्वचित् देशोप्यनुवर्तते इति रीत्या अत्र संघ इत्यस्य अत्र अनुवृत्तिः क्रियते पंक्ति 20 इति सूत्रे। तेन अत्र समूह अर्थे एव एतस्य प्रयोगस्य संघ इति वर्तते। संघः समूहः समुदायः इति इत्यनर्थानन्तरं तत्र सामान्येन प्राणिनाम् अप्राणिनां समुदायः संघः एव रूपेण संघस्य ज्ञानम् अत्र भवति। अत्र किञ्चित् चिन्तयति। अत्र कैयटः स कथयति ननु चोक्तं परिणाम चेत् पुनः स्वार्थे प्रत्यय विधानम् इति नैष दोषः द्रव्य संघयोर्दशतो संघे प्रत्ययो निपात्यते न तु द्रव्य संघे। यह द्रव्याणां द्रव्य संघस्य दशतां दशत संघस्य च पारिमार्थिको भेदो नास्ति केवलं बुद्ध्या परिकल्पते बुद्धि व्यवस्थापितार्थ निबंधनाच्च शब्दा बुद्धिम एव अर्थाकाराम उपजनयन्तः सत्यपि वास्तवे भेदे भेदम अवगमयन्ति। तात्पर्यं किमस्ति एतस्य? अत्र कैयटः कथयति, पूर्वं जिज्ञासां प्रकटयति। चोक्तं परिणामिनि चेत्
परिणामे चेत् भवन्ति तर्हि स्वार्थे प्रत्ययविधानं सति वार्तिककारस्य कथनं स्मारयति कैयटः तत्र दोषः कथं भवति यत् द्रव्यसंघयोः दशतोः संघे प्रत्ययः निपात्यते द्रव्यसंघयोः दशतोः अत्र द्रव्यसंघार्थे अत्र दशत इति शब्दः पतति तो द्रव्यसंघयोः दशतोः संघे प्रत्ययः निपात्यते संघार्थे प्रत्ययः निपातनं भवति न तु द्रव्यसंघे यतो द्रव्यस्यापि संघः भवति तो द्रव्यार्थे संघार्थे च अत्र उभयोः दशतोः द्रव्यसंघयोः दशतोः संघे प्रत्ययो निपात्यते तत्र तत्र न तु द्रव्यसंघे नैव निपात्यते यतो हि द्रव्यमपि अर्थः भवति संघोऽपि अर्थः भवति तो कस्मिन् संघे प्रत्ययः विधीयते द्रव्यसंघे प्रत्ययः न विधीयते यह द्रव्याणां द्रव्यसंघस्य दशत्संघस्य च पारमार्थिकः भेदः नास्ति द्रव्याणां द्रव्यसंघस्य दशतां दशत्संघस्य च पारमार्थिकः वास्तविकः भेदः नास्ति केवलं बुद्ध्या परिकल्पितः भेदः भवति या संघः भवति दशतां संघोऽपि संघः सामान्यरूपेणापि संघः केषां भवति द्रव्याणामेव भवति द्रव्याणामेव तत्र द्रव्यसंघः भवतु एवं रूपेण दशत्संघस्य दशसंघे दशसमुदायस्य स्वरूपं भवति तो दशत इति संख्या कस्य भवति द्रव्यस्य भवति अतः बुद्धिव्यवस्थापितार्थनिबन्धनाः शब्दाः भवन्ति बुद्धिम् एव अर्थाकाराम् उपजनयन्तः असत्यपि वास्तवे भेदे भेदम् अवगयन्ति बोधयन्ति इत्यर्थः तो एवम् अत्र विचारः प्रकटितः वर्तते तत्र कैयटेन अत्र न तु द्रव्यसंघे इति प्रतीकमादाय नागेश भट्टोपि किञ्चित् स्वकीयम् अत्र अभिप्रायं प्रकटयति तत्र दशतोः संघस्य 20 शब्देन अभिधानात् गोसंघे विवक्षिते दशत्संघद्वयात्मिका 20 परिमाणम् अस्य इत्यर्थे 20 गोसंघः इति भविष्यति यदा द्रव्यसंघे इति तत्र प्रयोगः स्यात् तदा यदा संघे प्रयोगः भवति तदा दोषः नास्ति किन्तु द्रव्यसंघे यदा प्रयोगः भवति तत्र दशतोः संघस्य 20 शब्देन अभिधानात् गोसंघे विवक्षिते दशत्संघद्वयात्मिका 20 परिमाणम् अस्य इत्यर्थे अत्र 20 गोसंघः इति तत्र प्रयोगः स्यात् अतः डुन् प्रत्ययः अत्र स्यात् अतः अत्र द्रव्यार्थे अत्र प्रत्ययः न भवति 20 गोसंघः इति च न भवति गवां 20 गो 20 इति च सिद्ध्यति इति इत्यर्थः तो एवं एतस्य प्रयोगस्य विषये पुनः अत्र तत्र शङ्कां विदधाति यतोहि अत्र कैयटस्य यत् कथनं वर्तते तत्र इह एवं रूपेण इह इति अत्र आगतः इह द्रव्याणां द्रव्यसंघस्य दशत्संघस्य पारमार्थिकः भेदः नास्ति इति प्रतीकमादाय अत्र वदति नागेशभट्टः एवञ्च गवां दशतोश्च तात्विकभेदाभावात् दशत्संघम् अपि प्रतिगवां गुणत्वम् उपपद्यते व्यभिचाराभावात् तु दशद्भ्यां 20 न विशेष्यते ततएव च सामानाधिकरणं वर्तते 20 गावः इति प्रयोगः तत्र भवति तो अत्र बुद्धि परिकल्पितार्थाभिधायित्वमेव शब्दानां येषां भवति बाह्यार्थाभिधानम् इति नास्ति इति रीत्या अत्र समाधानम् उक्तं वर्तते अतएव मञ्जूषायामपि तत् बुद्धि परिकल्पित भेदमादाय व्यवहारः अत्र वर्तते इति प्रतिपादितं वर्तते
तत्र बौद्धः अर्थः बौद्धः शब्दः तयोः तादात्म्यम् एव रूपेण तत्र प्रतिपादितमस्ति। अग्रे तावत् भाष्यकारः अत्र विचारं विदधाति यत् एते विंशत्यादयः शब्दाः एतेषां मुख्यः अर्थः कः भवति। तयेते विंशत्यादयः समुदाये सन्तः भाववचनाः भवन्ति। यदा एते विंशत्यादयः शब्दाः समुदाये अर्थे एतेषां प्रयोगः भवति तदा एते शब्दाः भाववचनाः नाम द्रव्यवाचकाः भवन्ति। भाववचनाः सन्तः गुणवचनाः भवन्ति। गुणवचनाः सन्तः अविशिष्टाः भवन्ति अन्यैः गुणवचनैः। तात्पर्यं किमस्ति एतस्य? अर्थात् निपातन सामर्थ्यात् विशिष्टे दाशते संज्ञे अर्थात् दशानां समुदाये वर्तमानाः एते भाववचनाः नाम द्रव्यवाचकाः भवन्ति। अत्र भावशब्देन अत्र कैयटः कथयति भावशब्देन अत्र धर्ममात्रम् उच्यते। अत्र धर्मस्य ग्रहणं भवति। नागेशभट्टसु वस्तुतः एते क्रियारूपा एव एक बुद्धि संबद्धत्व रूपस्य एक देश संबद्धत्व रूपस्य वा एक बुद्धि संबद्धत्व रूपस्य एक देश संबद्धत्व रूपस्य वा समूहस्य बंधन क्रिया रूपत्वात्। अतः भाववचनाः क्रियावचनाः इत्यपि अर्थः एतस्य नागेशभट्टमतेन भवति। तादृशाः सन्तः गुणवचनाः तत्सदृशाः भवन्ति। तो भाववचनाः सन्तः गुणवचनाः भवन्ति अर्थात् गुणवचनसदृशाः भवन्ति इत्यर्थः। अग्रे तावत् भाष्यकारः गुणवचनाः सन्तः अविशिष्टाः भवन्ति अन्यैः गुणवचनैः। यदा गुणवचनाः भवन्ति तदा अन्यैः गुणवचनैः अविशिष्टाः भवन्ति। तत् सामान्यत्वेन तेषां गुणवचनाः गुणबोधक शब्दः यथा शुक्लादिशब्दाः यथा वर्तते तैः शब्दैः गुणवाचिभिः शुक्लादिशब्दैः एते तत्र तुल्याः भवन्ति। अविशिष्टाः नाम तुल्याः भवन्ति इत्यर्थः। तो एवम् अत्र विचारः अत्र समागतः। अतएव अत्र गवां 20 गवां 100 गवां 100 एवं रूपेण अत्र षष्ठी समासः भवति। अग्रे तावत् पुनः विचारः भवति अन्येषु च गुणवचनेषु कदाचित् गुणः गुणिविशेषकः भवति तद् यथा शुक्लः पटः। अत्र ये अन्य गुणवाचिनः शब्दाः वर्तन्ते एतेषां गुणवाचिनां शब्दानां कदाचित् गुणसंज्ञकत्वेनापि गुणशब्दस्य प्रयोगः भवति। तेन सामानाधिकरणं जायते। यथा शुक्लः पटः शुक्लः शुक्ला शाटिका एवं रूपेण प्रयोगः भवति सामानाधिकरणे। यतो तत्र शुक्लशब्दः गुणवाची नास्ति अपि तु गुणिवाची वर्तते। एतद्विषये तत्र कैयटः अपि कथयति भाष्यकार वचनात् कर्तरिचिरि इति अनित्यः षष्ठी समास निषेधः से षष्ठ्या वा समासः अथवा गुणिनं विशिनष्टिकर्मण्य इति अत्र गुणविशेषकाः इति गुणिविशेषकाः इत्यस्य अर्थः भवति। गुणिविशेषकाः इत्यत्र अत्र गुणिविशेषकाः इत्यत्र समासः कथं स्यात् इति तदा समाधानद्वयं दत्तं कैयटेन। कर्तरिचरि अनित्यः षष्ठी समास निषेधः इति षष्ठी समासः अत्र भवति। अथवा से षष्ठ्या वा समासः भवति। अथवा गुणिनं विशिनष्टि इति गुणविशेषकः। अत्र कर्मण्येन अण प्रत्ययः तेन गुणविशेषः इति भवति। स्वार्थे कन् प्रत्ययः भवति। अतः गुणविशेषकः इति जायते। तो एवं रूपेण गुणविशेषक शब्दस्य तत्र सिद्धि अत्र
कैयटेन प्रतिपादितः वर्तते। अत्र पटः शुक्लः इत्यत्र गुणगुणिनोः अव्यतिरेक विवक्षया मतुलोभाद्वा सामानाधिकरण्यं वर्तते। अर्थात् शुक्लः पटः इति प्रयोगः कथं स्यात्? शुक्लः अत्र गुणः भवति, पटः अत्र गुणी भवति, तत्र उभयोः अत्र अव्यतिरेक विवक्षया कथं भवति? उच्यते मतुलोपाद्वा। अथवा अत्र शुक्लः वर्णः अस्ति, अस्य इति शुक्लः अत्र अर्षादिभ्यो अचितिन अच् प्रत्यय कृते सति अत्र शुक्ल शब्दः द्रव्यवाची भवति, तेन शुक्लः पटः इति प्रयोगः अत्र सामानाधिकरणे न जायते। अथवा मतुप्लोपः भवति, मतुप्लोपादवा सामानाधिकरणम्। एवं विंशत्यादीनामपि द्रव्येण सामानाधिकरण्यं भविष्यति मतुप्लोपात्। विंशतयः गावः इत्यर्थे अत्र विंशति शब्दः प्रयुज्यते द्रव्यवाचित्वेनापि। तत्र विंशति इत्यत्र लोपः भवति मतुपः एवं रूपेण प्रयोगः भवितुम् अर्हेत् शुक्लः पटः इति वत् इति एवं कथनं वर्तते। कदाचित् गुणिना गुणः व्यपदिश्यते, कदाचित् गुणिना गुणः अपि व्यपदिश्यते, तद् यथा पटस्य शुक्लः इत्यव्यवति प्रयोगः जायते। अर्थात् आधारांतर व्यवच्छेदात् व्यवच्छेदाय उपजात व्यतिरेकेण गुणिनः गुणः विशेष्यते, तेन पटस्य शुक्लः न शंखादे। एवं रूपेण अपि यत्र तथा कथनं वर्तते। तद् यथा तावत् उच्यते, भाष्यकारः अत्र उच्यते, तद् यदा तावत् उच्यते विंशत्यादयः दशदर्थे चेत् समास वचनानुपत्तिरिति सामानाधिकरण्यं तदा गुणगुणिनो। यदा विंशत्यादयः दशदर्थे वर्तन्ते तदा समास वचनानुपत्तिः, तत्र समास वचन तत्र समासः न भवति। सामानीकरणं तदा गुणगुणिनो, तदा गुणगुणो सामानाधिकरण्यं भवति। विंशतिः गावः एवं रूपेण तत्र बहुवचनं कथं न भवति तद्विषये अत्र उच्यते वचन परिहारः तिष्ठतु तावत्। अर्थात् वचन परिहार विषये अग्रे तत्र विवेचनं भविष्यति। अतएव उच्यते वचन परिहारस्तु परिहारः तिष्ठतु तावत्। परिणामिनि चेत् पुनः स्वार्थे प्रत्यभिधानं चेत् विंशत्यादयः शब्दाः परिणामिनि अर्थे वर्तन्ते, संख्ये अर्थे वर्तन्ते, तदा स्वार्थे प्रत्यभिधानं भवति। संहनने वृत्तः संहनने वर्तयिष्यते, संख्या संहनने वृत्तो द्रव्य संहनने वर्तिष्यते। अर्थात संहनन नाम संघा, तो संहनने वृत्तः संहनने वर्तिष्यन्ते। अर्थात समुदाय वर्तमानः शब्दः समुदाये एव तस्य विप्रयोगः स्यात्, प्रयोगः भविष्यति। यदा संख्यार्थे संघार्थे उभयार्थे वृत्तः अर्थात उभयार्थे तस्य शक्तिः वर्तते, तदा द्रव्यार्थमपि कथयति, समुदायार्थमपि कथयति। अतः संहननानां समुदायः संघाः इति तस्य तात्पर्यं वर्तते। अतएव अत्र उच्यते अथ षष्ठी तदा गुणिनः गुणो विशेष्यते। यदा गुणिवाचिनः शब्दः शब्देन गुणः विशेषः तदा षष्ठी भवति। यदा गवां विंशतिः एवं रूपेण शुक्लस्य पटस्य शुक्लः एवं रूपेण तत्र भवति। अत्र एतद्विषये प्रदीपकारः शोभनतया एतस्य विवेचनं विदधाति। सः कथयति अत्र वर्तिष्यते इति यत् प्रयोगः वर्तते। द्रव्यसंहनने वृत्तः द्रव्यसंहनने वर्तिष्यते। वर्तिष्यते इत्यस्य समाधानं वदति परार्थाभिधानं वृत्तिः विवक्षिता, न तु विंशति शब्दः कदाचिदपि गोसंख्ये वर्तते इत्यर्थः।
अत्र यः प्रयोगः वर्तते अथ षष्ठी तदा गुणिना गुणो विशेष्यते। तो गुणिना गवादिना इत्यर्थः। गुणः विंशतिः गुणः विशेष्यते तेन गवां विंशतिः इति प्रयोगः जायते। अत्र शङ्कते ननु दाशतस्य संघस्य गवादिः गुणी न भवति। दाशतस्य अर्थात् दशतः, दशति भवः दाशतः, तस्य दाशतस्य संघस्य अर्थात् दशत इति शब्देन कथितस्य संघस्य गवादिः गुणी न भवति। दशतौ हि तत्र गुणिनो भवतः। अतः कथम अत्र स्यात् प्रयोगः उच्यते नैष दोषः। गवां दशतोश्च तात्विक भेदाभावात्। गवां दशतोश्च तत्र तात्विक भेदः नास्ति। जो गवामेव संघः दशत शब्देन उच्यते, अतः गवां दशतोश्च तात्विक भेदः नास्ति। गवामपि गुणित्वात्, किन्तु गावः अपि गुणिनः सन्ति। तत्र अव्यभिचारात् दशता विंशतिः न विशेष्यते। दशति शब्देन विंशतिः न विशेष्यते। दशतोः विंशतिः अर्थात् दशतोः विंशतिः एवं रूपेण तत्र व्यवहारः न भवति। अपि तु गोभिस्तु अश्वादि व्यावृत्तये विशेष्यते। तर्हि गोभिः कथं तत्र विशेषणं दीयते? अश्वादि व्यावृत्ते दीयते। तेन गवां विषयतिर्गवामेव ग्रहणं स्यात्, अश्वानां विषयति अश्वानामेव ग्रहणं स्यात् इति एव रूपेण। पटस्य शौक्लम् इति पटेन शङ्खादि व्यावृत्ते शौक्लं विशेष्यते। न तु शुक्लेन गुणेन स्वसंवेतं गुणसामान्यं शुक्लस्य शौक्ल्यं न विशेष्यते। एवं रूपेण कैयटः एतस्य विचारस्य स्वरूपम् अत्र दर्शितवान्। अग्रे तावत् विचारः वर्तते भाष्यकारस्य वचन परिहारः उभयोरेवम्। अत्र वचन परिहारः उभयोः एवं भवति। उभयो नाम उभयोरपि पक्षो एवं कृत्वा वचन परिहारः। अर्थात् यत्र बहुत्वं कथं न स्यात्, एकत्वं कथं स्यात्, एकवचनमेव कथं भवति, बहुवचनं कथं न भवति। गवां विंशतिः इत्यत्र या विंशतिः गावः, अत्र विंशतयः गावः इति स्यात्। उभयोरपि पक्षयोः एवं कृत्वा वचन परिहारः। कथं वचन परिहारः भवति? तदा उच्यते समुदायाभिधाने गुणाभिधाने च। उभय पक्ष नाम समुदायाभिधान पक्षे गुणाभिधान पक्षे गुणिनभिधान पक्ष। तत्र समुदायाभिधाने तस्य एकत्वात् अत्र एकवचनं सिद्धमेव सामर्थ्यात्। अतः एक परिहृतः तत्र वचनदोषः। सामानाधिकरणे तु परिहारः उच्यते। कथं भवति तत्र उच्यते? अत्र यदि तर्हि इमे विंशत्यादयः गुणवचनाः स्युः सदर्भिः अन्यैः गुणवचनैः तेषां प्रयोगः भवति। अतः एव सधर्मभिः अन्यैः गुणवचनैः भवितव्यम्। अन्ये च गुणवचनाः द्रव्यस्य लिङ्गसङ्ख्ये अनुवर्तन्ते। अन्ये च गुणवाचकाः गुणवचनाः अर्थात् गुणः उच्यते अनेन इति गुणवचनाः गुणवाचकाः इत्यर्थः। गुणवचनाः द्रव्यस्य लिङ्गसङ्ख्ये अनुवर्तन्ते। यथा शुक्लं वस्त्रं शुक्ला शाटी शुक्ला वस्त्रा शुक्लौ कम्बलौ शुक्लाः कम्बलाः। तो यदसौ द्रव्यं श्रितः गुणः तस्य यल्लिङ्गं यद्वचनं तद्गुणस्यापि भवति। तो एवं एतेषामपि तत्र करणीयम्। तदा उच्यते विंशत्यादयः पुनः न अनुवर्तन्ते। विंशतिशब्देषु गुणवचनानां लिङ्गसङ्ख्या अनुवर्तनं न भवति। कथं न भवति? विंशत्यादयः पुनः न अनुवर्तन्ते। कथं न अनुवर्तन्ते? उच्यते अन्येपि वै गुणवचनाः न अवश्यं द्रव्यस्य लिङ्गसङ्ख्ये अनुवर्तन्ते। एवमपि तत्र गुणवाचकाः शब्दाः सन्ति ये द्रव्यस्य लिङ्गसङ्ख्ये न अनुवर्तन्ते। यथा गावो धनं पुत्रा अपत्यं। तो गावः धनम् इत्यत्र गावः धनाः इति न भवति।
गावः धनानि वा इत्यपि न भवति। एवं पुत्राः अपत्यम्, अत्र पुत्राः अपत्याः अथवा अपत्यानि इति न भवति। इन्द्राग्निदेवता, अत्र इन्द्राग्निदेवते इति न भवति। विश्वे देवा देवता, अत्र विश्वे देवा देवताः इति न भवन्ति। तो यावन्तस्ते वाशिताम् अनुयान्ति सर्वे ते दक्षिणा समृद्ध्या। तात्पर्यम् एवं वर्तते, तो यावन्तः ते तां वाशिताम् अनुयन्ति, अर्थात ये तत्र येन सामानाधिकरणं वर्तते तस्य तत्र ये अन्ये सन्ति ते यावन्तः ते तां वाशिताम् अनुयन्ति सर्वे ते दक्षिणा समृद्ध्याः। तो इत्यपि प्रयोगः वर्तते, यावन्तस्ते वाशिताम् अनुयन्ति सर्वे ते दक्षिणा समृद्ध्याः। तो इत्थम् अत्र प्रयोग विषये एतेषां परिकल्पनं वर्तते। अद्य अत्रैव विरम्यते। आगामिनि दिने एतस्य विषये पुनः विवेचनं भविष्यति। अत्रैव विरम्यते। अतएव सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।